ready, start. नमस्ते ओम श्री सीताराम चंद्राभ्यां नमः प्रविशतु महारण्यं रामो राजीवलोचना विराजं राक्षसं हत्वा शरभङ्गं ददर्श सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्याभ्रातरं तथा अगस्त्यवचना चैव चक्रायुधं शरासनं खड्गं च परमप्रीता तोनीचाक्षयसायको वसतस्तस्य रामस्य वने वनचरैः सह ऋषयोऽभ्यागमन् सर्वे सा ऐशो सतेषां प्रतिशुश्राव राक्षसानां तदा वने प्रतिज्ञातश्च रामेण वधासयति राक्षसान् ऋषीणामग्निकल्पानाम् अन्धकारण्यवासिनां. Thank you.